क्षम्यता क्षम्यता पितामह क्षम्यता क्षम्यता मया महत् प्रमादः कृतः अहं केवलं स्वस्य विषये एव चिन्तितवान् अहं भवतः विषये न चिन्तितवान् अहं तावत् स्वार्थी अभवम् यत् अहं त्वां नाशितवान् क्षम्यता क्षम्यता पितामह क्षम्यता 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 मा रोदे तू जागर तू अहं तुझ्या क्रुद्धः नास्मि रे अहं सर्वदा सर्वं सर्वाय ददामि यः याचते तस्मै अहं ददामि दानार्थं मम जन्म अस्ति दानार्थं मम जन्म अस्ति पितामह अन्यारोग्य वृक्षान् रोपयित्वा कटिबद्धः पृथिव्याः 60% वृक्षाः नाशिताः वृक्षाभावात् स्खलनं भवति हिमाचलप्रदेशे वायनाड जनपदे स्खलनात् 30 जनाः मृताः सर्वत्र हाहाकारः अभवत् अतः लोपितानां वृक्षाणां वृद्धिं कर्तुं मया प्रतिज्ञा कृता इदानीं कोऽपि पुत्रः वा पौत्रः वृक्षं न छिनत्ति वृक्षं न छिनत्ति वृक्षाः रक्षणीयाः वृक्षरक्षणेन मातृभूमोः रक्षणं भवति धूळ म्हणतात हात द्या